षष्ठः पाठः अभयदा माता। लोके कष्टताम् अनुभवन्तः निरालम्बाः बहवः बालाः सन्ति। तान् अधिकृत्य विचारयामः। एते के? एतेषां गृहं कुत्र? एतेषां जीवनं सुखकरं वा? एते कथं विद्याभ्यासादिकं कुर्वन्ति? एतेपि सुखजीवनं कर्तुम् अर्हाः न किम्? लोके दुःखितानां निरालम्बानां च समुद्धरणार्थं स्वजीवितं समर्पितवन्तः बहवः महात्मानः सन्ति। तादृशेषु प्रातः स्मरणीया भवति मदर् तेरेसा। तां मातरम् अधिकृत्य पठामः। नगरेषु अनेके अनाथबालाः इतस्ततः अटन्ति। जीवनं नेतुम् अशक्ताः ते अत्यन्तं क्लेशम् अनुभवन्ति। बालानाम् एताम् अवस्थां मदर् तेरेसा ज्ञातवती। सा अनाथानां बालानां रक्षणोपायम् अचिन्तयत्। एतेषां संरक्षणाय सा शिशुभवनानि अस्थापयत्। तेभ्यः विद्याभ्यासादिकं ददौ। ते बालाः पश्चात् सद्गुणसम्पन्नाः उत्तमपौराः च भूत्वा जीवितम् अनयत्। महती सा निराश्रयाणां रोगातुराणां मानवानां परिचरणं संरक्षणं च अकरोत्। एतादृशीं भूतदयां पुरस्कृत्य सा अनेकान् पुरस्कारान् अलभत। तेषु भारतरत्नपुरस्कारः, मैग्सेसे पुरस्कारः, नोबेल् पुरस्कारः च अस्ति।